श्री गणेशाय नमः। श्री गुरुवे नमः। नमो नमः। प्रेयांसः छात्राः वयं प्रयोगमुखं पठामः। इतः पूर्वं कर्तुः भेदाः अस्माभिः पठिताः। पंचविधः कर्ता इत्यादि रूपेण। इदानीं कतिविधं कर्म इति पश्यामः। सप्तविधं कर्म: ईप्सितं कर्म, अनीप्सितं कर्म, ईप्सितानीप्सितं कर्म, अकथितं कर्म, कर्तृकर्म, अभिहितं कर्म, अनभिहितं कर्म चेति। तत्र प्रथमं ईप्सितं कर्म। यथा पुण्यं करोति श्राद्धः, श्राद्धः पुण्यं करोति। श्रद्धा यस्यास्ति यस्मिन् वा तदवतः पुरुषस्य ईप्सितं पुण्यम्। अतएव कर्तुरीप्सितमं कर्मेति कर्मसंज्ञा कर्मणि द्वितीयेति द्वितीया विभक्तिः अत्र। एवमेव ओदनं भुङ्क्ते ब्राह्मणः, ब्राह्मणः ओदनं भुङ्क्ते। गंगां चलति सुकृते, कर्तुरीप्सितमं कर्मेति कर्मसंज्ञा कर्मणि द्वितीयेति द्वितीया विभक्तिः भवति। द्वितीयम् अनीप्सितं कर्म। यथा विषं भक्षयति क्रुद्धः, अहिं लङ्घयति बालकः, कंटकं मर्दयति मद्यपः। क्रुद्धः विषं भक्षयति, बालकः अहिं लङ्घयति, मद्यपः कंटकं मर्दयति। तथा युक्तं चानीप्सितम् इति कर्मसंज्ञा कर्मणि द्वितीयेति द्वितीया विभक्तिः भवति। तृतीयम् ईप्सितानीप्सितं कर्म। मिलितं कर्म ईप्सितानीप्सितं कर्मेति। यथा सरजः पायसं भक्षयति बालकः, बालकः सरजः पायसं भक्षयति। पायसं भक्षयन् तत्र पतितं रजोपि भक्षयति बालकः इत्यर्थः। चोरं पश्यति, अनीप्सितम् अपि चोरं पश्यति। चतुर्थं कर्म अकथितं कर्म। यथा दुहि गां दोग्धि दुग्धं गोपालकः, गोपालकः गां दुग्धं दोग्धि। याचि राजानं कम्बलं याचते ब्राह्मणः। रुधि ब्रज मवरुणधिगां गोपालकः। प्रच्छि माणवकं पृच्छति पंथानं पथिकः। भिक्षि राजानं भिक्षते सुवर्णं ब्राह्मणः। चिय वृक्षमवचिनोति फलानि वनेचरः। ब्रुवि शिष्यं ब्रवीति शास्त्रं गुरुः
सासि पुत्रमनुशास्ति शास्त्रं पिता दुहि याचि रुधि प्रक्षि भिक्षि चिया दुहि याचि रुधि प्रक्षि भिक्षि चिया मुपयोग निमित्तमपूर्व विधौ ब्रुविशासि गुणेन च यत सचते तदा कीर्तितमाचरितं कविना कारिकेयम् अकथितं च इति सूत्रे महाभाष्ये पठितास्ति तत एव इयम् उद्धृतास्ति। अस्य व्याख्यानं करोति आचार्य धर्मकीर्तिः। अस्यायमर्थः येषां धातूनामुपयोगनिमित्तं यत् कारकं तदा कीर्तितम् अकथितं कविना ग्रंथकारेण आचरितम्। अपूर्व विधौ पूर्व विध्यभावे सति अपादानादि विशेष संज्ञा रहितस्य कारकस्य कर्म संज्ञा अकथितं चेत्यनेन अपादानादि विशेष संज्ञाभिः यत् न कथितं तदा कीर्तितम् इत्यर्थः। ब्रुविश्च शासिश्च ब्रुविशासी तयोः गुणः ब्रुविशासी गुणः ब्रुविशासी गुणेन प्रधान कर्मणा यत् सचते यत् संबध्यते तदपि कर्म कविना अकीर्तितम् अकथितम् आचरितम्। अस्य विस्तृतं व्याख्यानं भागे वयं द्रक्ष्यामः। कर्तृकर्म पंचमं कर्तृकर्म यथा ग्रामं गच्छति पथिकः तम अन्यः प्रयुङ्क्ते गच्छ गच्छेति तदा हेतुमति चेति णिच् गमयति ग्रामं पथिकं देवदत्तः। अयम् इदं गत्यर्थकस्योदाहरणम्। गमयति ग्रामं पथिकं देवदत्तः। देवदत्तः पथिकं ग्रामं गमयति इति गत्यर्थकस्योदाहरणम्। बुध्यते शास्त्रं शिष्यः। शिष्यः शास्त्रं बुध्यते। बोधयति शास्त्रं शिष्यम् उपाध्यायः। उपाध्यायः शास्त्रं शिष्यं बोधयति। बुद्ध्यर्थकस्य इदम् उदाहरणम्। भुङ्क्ते भक्तं विप्रः। विप्रः भक्तं भुङ्क्ते। भोजयति विप्रं धार्मिकः। प्रत्यवसानार्थस्य इदम् उदाहरणम्। पठति विप्रो वेदम्। विप्रः वेदं पठति। उपाध्यायः विप्रं वेदं पाठयति। शब्द कर्मकस्योदाहरणम्। अकर्मकस्योदाहरणम्
आस्ते देवदत्तः आशयति देवदत्तं यज्ञदत्तः शेते पतिः साययति पतिं भार्या अकर्मकानामुदाहरणम् इदम्। गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणामनि कर्तासनौ गत्यर्थानां बुद्ध्यर्थानां प्रत्यवसानार्थानां शब्द कर्मणां अकर्मकानां च धातूनां प्रयोगे औण्यन्ते यः कर्ता स ण्यन्ते कर्म भवति अस्य नाम कर्तृकर्म। येषामिति किम? येषाम अर्थात गति बुद्धि प्रत्यवसानार्थक शब्द कर्मक अकर्मकानाम इति किम अन्येषां मा भूत पचति ओदनं देवदत्तः पाचयति ओदनं देवदत्तेन राजा। गत्यर्थेषु मध्ये निवह्योः प्रतिषेधो वक्तव्यः। नयति भारं भारिकः भारिकः भारं नयति भारिकेन भारं नाययति साधुः। वहति भारं भारिकः भारिकः भारं वहति साधुः भारिकेन भारं वाहयति। प्रत्यवसानम् अव्यवहारः अव्यवहारस्य अर्थः भोजनम्। तदर्था ये प्रत्यवसानार्थाः तेषु मध्ये आदिखाद्योः प्रतिषेधो वक्तव्यः। अति भक्तं विप्रः विप्रः भक्तं अति। आदयति भक्तं विप्रेण राजा राजा भक्तं विप्रेण आदयति। खादति विप्रः खादयति विप्रेण राजा। अभिहितं कर्म यथा कटः क्रियते देवदत्तेन इति। भारो नीयते नीचेन ओदनः पच्यते सूपकारेण। षष्ठम अभिहितं कर्म यथा अभिहितं कर्म षष्ठम यथा कटः क्रियते देवदत्तेन भारो नीयते नीचेन ओदनः पच्यते सूपकारेण ग्रामो गम्यते राजा। कार्यं क्रियते मंत्रिणा शास्त्रं श्रूयते पंडितेन। ओदनो भुज्यते क्षुधार्तेन पयः पीयते तृषार्तेन। अभिहिते कर्मणि प्रातिपदिकार्थमात्रे प्रथमा
अनभिहिते कर्तरि तृतीया भवति। एवं पश्यतु, कटः क्रियते देवदत्तेन, कर्मणि प्रत्ययः, कर्तृप्रत्यये देवदत्तः कटं करोति, भारो नीयते नीचेन, नीचः भारं नयति, ओदनः पच्यते सूपकारेण, सूपकारः ओदनं पचति, ग्रामो गम्यते राजा राज्ञा, ग्रामो गम्यते राज्ञा, राजा ग्रामं गच्छति, कार्यः क्रियते मन्त्रिणा, मन्त्री कार्यं करोति, शास्त्रं श्रूयते पंडितेन, पंडितः शास्त्रं शृणोति, ओदनं भुज्यते क्षुधार्तेन, क्षुधार्तः ओदनं भुङ्क्ते, पयः पीयते तृषार्तेन, तृषार्तः पयः पिबति, अविहिते कर्मणि प्रातिपदिकार्थमात्रे प्रथमा, अनभिहिते कर्तरि तृतीया। अत्र अनभिहितं कर्म सप्तमं कर्म, अनभिहितं कर्म यथा कटं करोति नरः, ग्रामं गच्छति पथिकः, शास्त्रं शृणोति पंडितः, व्याकरणम् अधीते छात्रः, तृषार्तः पिबति पानीयं, गोपः गां गणयति, अभिहिते कर्मणि इति अनभिहिते कर्मणि, अनुक्ते कर्मणि द्वितीया। इति कभागस्य सप्तविधस्य कर्मणः विवरणं सम्पूर्णम्। अस्मिन् प्रसंगे विस्तृतं विवरणं खभागे वयं द्रक्ष्यामः। जयतु भारतं, जयतु संस्कृतम्।